तु अद्य प्रश्नपत्राणां पाठनं भविष्यति। तत्र नियमः भवति, निर्देशः भवति, तथापि बहवः एवं कुर्वन्ति यत् निर्देशानां पालनं न कुर्वन्ति। तु केचन तत्र नियमाः सन्ति, तान् नियमान् एकवारं वयं पश्यामः। नियमाः के? तत्र यदा परीक्षा दास्यन्ति भवन्तः, तत्र भवतां नाम भविष्यति, नाम स्थापयिष्यन्ति, दूरवाणीसङ्ख्या इत्युक्ते मोबाइल नंबर, स्वकक्षायाः उपस्थितिदिनानि, कति दिनानि भवन्तः उपस्थिताः आसन् तत् अत्र स्थापयिष्यन्ति। यत्किमपि स्थापयिष्यन्ति, यः मम पार्श्वे सूचना अस्ति एव, कः कति दिनं यावत् आगतवान् अस्ति। एक-द्विदिवसं यावत् भवितुं शक्नोति अग्रे पृष्ठे, किन्तु प्रायः। अनन्तरं तत्र भवत्याः कक्षा का, तत्र कक्षाविषये लेखिष्यन्ति। तत्र मम नाम उपरि भविष्यति 8 AM A सेकेंड गोपाल मिश्रः, तद् स्थापयिष्यन्ति नाम। अनन्तरं तत्र प्रश्नपत्राणां विवरणं भविष्यति, किन्तु तत्र अवधेयः विषयः एवम् अस्ति यत् नाम, पितुः नाम इत्यादिकं तत्र सर्वमपि स्थापनीयं देवनागरी लिप्यां। देवनागरी लिप्यां कथं दर्शयामि तदपि। महोदय, दृश्यते? वदतु विडामले। भवतः ध्वनिः न आगच्छति। मम ध्वनिः न आगच्छति? अस्तु, इदानीम् आगच्छति। अधुना आगच्छति। अधुना आगच्छति। अधुना गच्छति अथवा आगच्छति? आगच्छति। अस्तु, तर्हि अत्र प्रश्नपत्रमस्ति गतमासस्यैव। एवमेव तत्र प्रश्नपत्रम् आगमिष्यति। उत्तरप्रदेश संस्कृत संस्थानं द्वितीयस्तरीय संस्कृतभाषा शिक्षणकक्षा सार्ध-1 समयः भविष्यति, 1.5 घण्टा, हाफ एंड 1 आवर। प्रश्नपत्रे 100 प्रश्नाः सन्ति, नाम 100 क्वेश्चन्स। सर्वे प्रश्नाः समाधेयाः, सर्वेषां प्रश्नानाम् उत्तराणि दातव्यानि। प्रत्येकं प्रश्नस्य कृते एकः अङ्कः निर्धारितः, नाम एकः अङ्कः तत्र भवति एकस्य प्रश्नपत्रस्य कृते। एकस्य प्रश्नस्य कृते एकः अङ्कः, तर्हि 100 प्रश्नानां 100 अङ्काः दीयन्ते। प्रश्नस्य उत्तरं शुद्धं चेदेव अङ्कः प्रदास्यते। नाम तत्र तत्तु अस्ति एव, शुद्धम् उत्तरं दास्यन्ति तदैव अङ्कः मिलिष्यति। अतः श्रद्धापूर्वकं, सावधानेन, सावधानतया च प्रश्नपत्रम् अवलोक्य उत्तरं चिनोतु, नाम ध्यानेन उत्तराणि ददतु। अनन्तरम् अस्ति, परीक्षायाः समाप्तितः पूर्वमेव सावधानतया उत्तराणि परिशीलयतु। उत्तरसमर्पणानन्तरं पुनः संशोधनं न शक्यते। उत्तराणि एकवारं पुनः सबमिट यदा कुर्वन्ति ततः पूर्वम् एकवारं द्रष्टुं शक्नुवन्ति। द्वितीयं, शिक्षकस्य नाम तत्र ध्यानेन पश्यन्तु यत् मम एव नाम भवेत्,
अन्यस्मिन् शिक्षके प्रेषयिष्यन्ति, नाम स्थापयिष्यन्ति, सः यदि प्रमाणपत्रं न दास्यति तर्हि मम दोषः नास्ति। स्वयमेव त्रुटिपूर्वं कुर्वन्ति किमपि तदा मम न कोऽपि दोषः। अतः अनन्तरं परीक्षायाः अनन्तरं स्क्रीन्शाट् स्वीकृत्य स्थापयन्तु, यः यः समर्पितवान्, सबमिट् कृतवान्। अनेन ज्ञानं भविष्यति यत् परीक्षा तस्य समाप्ता। येन अन्तर्जालिकी कापि समस्या समागच्छति चेत् भवतां पार्श्वे किमपि प्रमाणं भवेत्। तत्र सर्वप्रथमम् ईमेल्, ततः परं भवतः भवत्याः नाम स्पष्टरूपेण लिखितमस्ति, कृपया देवनागरी लिपि में नाम लिखें। देवनागरी लिपि कीदृशी भवति? एवमेव संस्कृत भाषायाम अथवा हिंदियां में यथा लिखन्ति तथैव। अब इसमें आंग्ल रोमन लिपि का प्रयोग नहीं करेंगे जैसे यहाँ योर आंसर किया गया है। इसी प्रकार से आपको नाम लिखना है। प्रमाण पत्रम संस्कृत भाषायाम एवं लिख्यति, अतः नाम देवनागरी लिप्याम् एव स्यात्, अन्यथा प्रमाणपत्राय नाम न गमिष्यति। सूचना भवति तथापि बहवः तथैव कुर्वन्ति। अनन्तरं मम कृते तत्र भवति संशोधनीयं भवति, संशोधयित्वा प्रेषयामि। अतः प्रयासं कुर्वन्तु तथा न स्यात्। दूरवाणीक्रमाङ्कः, ततः परं पितुः नामपि देवनागरी लिप्यामेव लेखनीयम्। स्वकक्षायाः उपस्थितिदिनानि, ततः परं स्वस्य कक्षां चिनोतु। यथा अत्र अस्ति तत्रैव तथापि स्यात्। ATM सेकंड A गोपालमिश्रः, मन्ये तथैव तस्मिन् दिवसेऽपि भविष्यति A एव। अनन्तरम् अत्र प्रश्नपत्रम् अस्ति। तर्हि द्वितीयं प्रश्नपत्रं यदस्ति तदपि द्रष्टुं शक्नुमः, एतदपि द्रष्टुं शक्नुमः, समस्या नास्ति। तर्हि उ इत्यस्य उच्चारणस्थानम् अस्ति, न जाने कुतः मशकाः समागताः, एतावताः कर्तयन्तः सन्ति, किं वदामि। उ इत्यस्य उच्चारणस्थानम् अस्ति, वदन्तु किम् अस्ति? महोदय कंठ। वाह। अन्ये? ओठौ। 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 तत्र किं भवति? अको विसर्जनीयानां कण्ठः, इच्यशानां तालु, ऋटुरसानां मूर्धा, लृतुलसानां दन्ताः, उपुपद्मानीयानाम् ओष्ठौ। न कि होठौ? अपु अहं चिन्तितवती अपु ओ तत्र ओ दृष्टवती। अस्तु, अहं चिन्तितवान् भवती होठौ वदति। चलतु। द्वितीयः प्रश्नः अयमस्ति, पितरः इत्यस्य प्रातिपदिकं किम्? चत्वारः विकल्पाः भवतां सम्मुखे सन्ति। संगणक महोदय कृपया उत्तरं वदतु। भवती दूरवाणीं कृत्वा प्रष्टुमपि शक्नोति, विकल्पः अस्ति। यदि एतत् उत्तरं सम्यक् दास्यति तर्हि भवती 1000 रूप्यकाणि प्राप्स्यति। सम्यक् उत्तरं किम्? धनविषये श्रुत्वा तु सर्वे शॉक्ड् अभवन्, न वदन्ति के? पितृ। अस्तु, पितृति शब्दं कुञ्ची मध्ये स्थापयतु संगणक महोदय। शोभनम्, उत्तमम्। भवन्तः तत्र प्राप्तवन्तः सम्यक् उत्तराणि। महोदय पटलं न दृश्यते। न दृश्यते? पटलं न दृश्यते। भवत्या दृश्यते न दृश्यते? दृश्यते परन्तु
षड्विंशति प्रश्नः अच्छा, ओ द्वितीयं दृश्यते, द्वितीयम् एवम्। आम् महोदय। आम वही तो। वही तो। तो अभी तक ऐसे ही केवल देख ही रहे थे क्या? दिख नहीं रहा था तब भी? बताना चाहिए। मैंने सोचा शायद मुझे नहीं दिख रहा। चलतु यूट्यूब मध्ये अस्ति, यूट्यूब मध्ये तत्र सम्यक् भविष्यति। ते ज्ञातवन्तः? आम अधुना दृश्यते। द्वितीयः प्रश्नः भवतां सम्मुखे अयमस्ति। पितरः इत्यस्य प्रातिपदिकं किम्? पिता, पितृ। पितृ। अस्तु, पितृ समीचीनम्। तर्हि पितृ समीचीनः, समीचीनः उत्तरं, शोभनं, भवन्तः प्राप्तवन्तः एकसहस्रम्। अग्रिमः प्रश्नः भवतां सम्मुखे अयम्। विधाता इत्यस्य अन्तं किम्? आकारान्तम्। आकारान्तं। आकारान्तम्। प्रथमं वाक्यं सम्यक्। आकारान्तम्। आम्। आकारान्तम्। आ आ आ। उकारान्त महोदय द्वितीयम्। अस्तु, आम् आम्। ऋकारान्त। सर्वेपि फेल अभवन्। धापु चौधरी इदानीं प्राप्तवती सम्यक स्थानम। अब एक बार जो बोल दिए वही माना जाएगा, विकल्प बदलने का अवसर नहीं मिलेगा। बारं बारं यदि परिवर्तयन्ति तत्र तत्र अवसरः न मिलिष्यति न। तर्हि ऋकारान्तं विधातृ इति शब्दः, यथा पितृ पिता, भ्रातृ भ्राता, तथैव विधातृ विधाता। चतुर्थः प्रश्नः अस्माकं सम्मुखे अस्ति अयम्। तर्हि कंप्यूटर जी दर्शयतु। यतीत्यस्य प्रथमा विभक्तौ एकवचन रूपं वर्तते। तृतीयं। यतिः। यतिः बराबर। यतिः, अस्तु, समीचीनम् उत्तरं भवताम्। भवन्तः अग्रे गतवन्तः। चलन्तु तर्हि। गुरुश्रोत्री इत्यनयोः प्रथमा विभक्तेः द्विवचनान्तं रूपं चिनुत। द्वितीयम्। द्वितीयविकल्पः। तृतीयम्। श्रोतारौ। श्रोतारौ गुरु श्रोतारौ। तर्हि कथमः विकल्पः? द्वितीयः विकल्पः, अस्तु। द्वितीयः विकल्पः, संगणक महोदय
लॉक करोतु। समीचीनम् उत्तरं भवताम्। चलतु अग्रे चलामः। अग्रिमः अस्ति भवतां सम्मुखे प्रश्नः अयम्। लज्ज धातुः अस्ति। चत्वारः विकल्पाः सन्ति। अत्र भवन्तः वदन्तु किं भविष्यति। आत्मनेपदी। इतनी जल्दी बिना बताए पहले प्रश्न तो होने दीजिए पूरा। एतावत् शीघ्रतायां वदिष्यन्ति। वदन्तु। टाइमर चलित। तर्हि आत्मनेपदी इति। अस्तु अस्तु तर्हि आत्मनेपदी इति सम्यक् उत्तरमस्ति भवताम्। अग्रिमे चलामः। यतते इत्यस्य प्रथमपुरुषस्य द्विवचनान्तं बहुवचनान्तं च रूपं चिनुत। समयः इदानीम् आरम्भः अभवत्। चतुर्थः यतेते यतं यतन्ति। चतुर्थः विकल्पः। अस्तु संगणक महोदय लॉक करोतु। पश्यामि सर्वमपि आगच्छन् अस्ति वा न। अस्तु आगच्छति। तर्हि उत्तरं भवतां समीचीनमस्ति। अग्रे चलामः। शिशुः एदते इत्यस्य बहुवचनान्तं वाक्यं भवति। समयः भवताम् आरम्भः अभवत् इदानीं। केशवः द्वितीयः विकल्पः। तृतीयः विकल्पः सर्वे वदन्ति। अस्तु संगणक महोदय पश्यतु। सम्यक् उत्तरमस्ति भवताम्। चलतु। एवमेव चिन्तयामि किञ्चित् इफेक्ट् योजयित्वा प्रश्नानां भविष्यति अग्रे। इतः परम् अरे भैया पूरा तो होने दीजिए। पहले प्रश्न नहीं बताया गया। प्रश्नं तु वदामि पूर्वम्। रणे म्रियन्ते अत्र किं भविष्यति। योद्धारः रणे म्रियन्ते। किम तर्हि चतुर्थः विकल्पः समीचीनः। योद्धारः योद्धा योद्धारौ योद्धारः। योद्धा रणे म्रियते योद्धारौ रणे म्रियेते योद्धारः रणे म्रियन्ते। अहं संस्कृतोन्नतिम् अपेक्षे इत्यस्य प्रथमपुरुषवाक्यं भवति। इदानीं भवतां पार्श्वे समयः आरम्भः कुञ्चित्। चिन्तयन्तु। दूरवाण्या सम्भाषणं कर्तुम् इच्छन्ति चेत् सः अपि विकल्पः अस्ति भवतां पार्श्वे। समयः समाप्तः। इदानीम् अग्रे अहं नाम स्वीकृत्य वदिष्यामि। स एव वदिष्यति न। तर्हि अत्र अस्ति कः प्रथमः विकल्पः। एषः संस्कृतोन्नतिम् अपेक्षते। अस्तु समीचीनः। अग्रे यस्य नाम स्वीकरिष्यामि स एव वदिष्यति न। अग्रे अस्ति त्वम् ऊह शङ्क च
चत्वारः विकल्पाः अस्माकं पुरतः सन्ति। तर्हि अत्र वदिष्यति इडामला। भवत्याः समयः आरम्भः द्वितीय भवति। विकल्प द्वितीय विकल्प उभते सस्ते। द्वितीयः विकल्पः एकवारं चिन्तयतु भवती, तावत् समयः अस्ति भवत्याः पार्श्वे। अन्यथा यदि अस्मिन् क्रमे असम्यक् करिष्यति तर्हि पुनः 10,000 रूप्यकेषु आगमिष्यति। सम्यक् भविष्यति तर्हि 10,000 रूप्यकाणि। सम्यक् महोदय, द्वितीय विकल्प। द्वितीय विकल्प अस्तु। संगणक महोदय उत्तरं सम्यक् करोतु। उत्तमः। तर्हि भवती प्राप्तवती 10,000 रूप्यकाणि। अग्रे चलामः। स्मरणे करोतु, अन्यथा अनन्तरं वदिष्यति। यदि इतोपि अधिकं सुखं कामये तर्हि एव अहं स्पर्धा। अत्र धातुद्वयम् अस्ति। अत्र वक्तव्यं कुत्र किं भविष्यति। तर्हि अत्र अधुना वदिष्यति रक्षिता महोदय, भवत्याः समयः आरम्भः अभवत् इदानीं। अस्तु रक्षिता महोदय इदानीं बहिः अस्ति। अत्र तु जीवनरक्षा द्वे एव। धापु चौधरी वदिष्यति। भवत्याः समयः आरम्भः। विकल्पः सम्यक् सम्यक् अस्ति। प्रथमः विकल्पः। अग्रिमे सेजल मोदी महोदयः हस्तम् उत्थापितवती। सा वदिष्यति कथमः विकल्पः अत्र समीचीनः अस्ति। कामये स्पर्धे तृतीयः विकल्पः भवती वदति। ऐरल कुमार महोदयः अपि तृतीयं विकल्पं वदति न। अस्तु अग्रे हस्तम् उत्थापितवती आसीत्। अब 2 विकल्प और बचे हैं, दूसरा और चौथा। तदपि कोऽपि वदेत्। ज्योत्सना दाते महोदय भवती किं वदति। कामये स्पर्धे तृतीयः विकल्पः। तृतीयः विकल्पः। अस्तु अस्तु तर्हि समीचीनः उत्तरः, समीचीनम् उत्तरम् अस्ति कामये स्पर्धे। उत्तमम्। तर्हि भवन्तः अपि प्राप्तवन्तः 10,000 रूप्यकाणि। ऑनलाइन प्रेषयिष्यामि समूहे एव। अग्रिमः प्रश्नः भवतां सम्मुखे अयम् आगच्छति। युवतिः धेनुः दुहिता इत्येतानि पदानि सन्ति। अत्र पश्यामि कः वक्तुम् इच्छति। हस्तः हस्तमुत्थापितवान्। तर्हि अत्र रक्षिता मेघा महोदय वक्तुम् इच्छति। स्त्रीलिङ्गपदानि। रक्षिता महोदय अजन्त स्त्रीलिंग पदं वदति। अग्रे अन्यः कः अस्ति। एक निमेषः अहं पश्यामि के हस्तम् उत्थापितवन्तः। कुमकुमाद्या झा भवती किं वदति। द्वितीय विकल्पः अजन्त स्त्रीलिङ्गपदानि। अजन्त स्त्रीलिङ्गपदानि। अस्तु तर्हि जनद्वयस्य उत्तरमस्ति अजन्त स्त्रीलिङ्गपदानि। तर्हि संगणक महोदय अत्र तालं ददातु। उत्तमम् उत्तरं भवन्तः प्राप्तवन्तः। तत्र चलन्तु अग्रे चलामः।
अंगुलिमात्र इत्यनयोः प्रथमायाः द्विवचनान्तं रूपं चिनुतो। अग्रिमः प्रश्नः अस्ति यदि एतत् सम्यक् वदिष्यन्ति तर्हि 1,00,000 रूप्यकाणि प्राप्स्यन्ति। तर्हि सर्वप्रथमम् ऐरल् कुमार महोदय हस्तमुत्थापितवान् अस्ति। भवतां समयः आरम्भः भवति इदानीं। गीता महोदय। महोदय अङ्गुलीमातरौ प्रथमः विकल्पः। ऐरल् कुमार महोदय भवान् किं वदति? एवं महोदय सर्वमेव अङ्गुलीमातरौ एव अहमस्मि। अङ्गुलीमात्रौ एव। अस्तु तर्हि लाक् करोमि। अङ्गुलीमातरौ समीचीनम् उत्तरं भवताम्। अस्तु चलन्तु। तर्हि भवन्तः 1,00,000 रूप्यकाणि प्राप्तवन्तः। धन्यवादः। स्वागतं स्वागतम्। अग्रिमः प्रश्नः अस्ति भवतां सम्मुखे अयम्। वध्वः। तर्हि भवतां समयः इदानीम् आरम्भः भवति। वदिष्यति माधवी महोदय। वध्वः दूसरा विकल्प। वध्वः द्वितीय विकल्प। द्वितीयं विकल्पं वदति भवती। अस्तु तर्हि वधूः वध्वः वध्वाः वधवः अत्र एते विकल्पाः दत्ताः सन्ति। एतेषु भवती द्वितीयं विकल्पं स्थापयति न? चिन्तयतु तावत् भवत्याः पार्श्वे समयः अस्ति 10 सेकेण्ड् इत्यस्य। लॉक करोमि। अस्तु शोभनं भवती विजितवती। इदानीं भवती अपि 1,00,000 रूप्यकाणि प्राप्तवती। अनन्तरं समूहे मेलिष्यति। तर्हि वध्वः इत्यस्य प्रथमायाः बहुवचनं वधू इत्यस्य वध्वः। शोभनम्। अग्रिमः प्रश्नः भवतां सम्मुखे आगच्छति। अग्रिमः प्रश्नः भविष्यति कुमकुम आद्या झा महोदयायै। तर्हि सा सज्जिता स्यात्। कृतिधेनु इत्यनयोः सप्तम्याः बहुवचनान्तं रूपं चिनुत। भवत्याः समयः आरम्भः भवति अधुना। प्रथमः विकल्पः कृतेषु धेनुषु। प्रथमः विकल्पः इति वदति भवती। एकवारं चिन्तयतु, ध्यानेन पश्यतु। कृतेषु धेनुषु। अस्तु। तर्हि समीचीनम् उत्तरमस्ति भवत्याः अपि। कृतिषु धेनुषु। भवती अपि 1,00,000 रूप्यकाणि प्राप्तवती। अग्रिमः प्रश्नः भविष्यति। के सन्ति अत्र पश्यामि। ज्योत्स्ना दाते महोदयायै अग्रिमः प्रश्नः यः अस्ति। धेन्वै स्वस्रे इत्यनयोः पदयोः प्रातिपदिकं चिनुत। भवत्याः समयः आरम्भः भवति अधुना। तृतीयः विकल्पः धेनुः वस्त्रु। धेनु वस्त्रु। एकवारं ध्यानेन पश्यतु। वस्त्रु। ध्यानेन पश्यतु एकवारं। द्वितीयः। अस्तु तर्हि लॉक करोमि। संगणक महोदय स्वीकरोतु। धेनु स्वस्री।
समीचीनम् उत्तरम् अस्ति भवत्याः। भवती अपि 1,00,000 प्राप्तवती। अग्रिमे चरणे कः कः भविष्यति पश्यामि। अग्रे अस्ति अस्माकं सम्मुखे प्रश्नः नवीनः। सक्थीनि अस्थीनि इत्यनयोः वचनं किम्? अत्र अयं प्रश्नः भविष्यति रमा सुन्दर राजन् महोदयायै। समयः आरम्भः भवति अधुना। द्विवचनं वनरन भवती सहायतां स्वीकर्तुं शक्नोति। अन्यस्य स्वाति कीर्तने महोदय सहायतां करोतु। महोदयाः केवलं बहुवचनं इति चिन्तयामि। पुनः एकवारं पश्यतु। केवलं द्विवचनं महोदय। केवलं द्विवचनं। गीता महोदय द्विवचनं द्विवचनम् अस्ति चेत् दीर्घनी आगच्छति किल। केवलं बहुवचनमस्ति। केवलं बहुवचनं प्रथमविकल्पः एव। फलस्य रूपं स्मरणे अस्ति कस्यापि? केवलं द्वितीयवचनं महोदय। तर्हि यथा फलानि भवन्ति न, फलानि पुस्तकानि, तथैव सक्ति इत्यस्य सक्थीनि अस्थीनि इति चलति। अतः किं भविष्यति? केवलं बहुवचनं। येषाम् अस्ति ते 1,00,000 प्राप्स्यन्ति। ये असम्यक् उत्तरं दत्तवन्तः ते पुनः 10,000 अभवन्। तेषां माइनस् अभवन्। महोदय अहं प्रथमतया उक्तवती अतः अस्तु। भवत्या भविष्यति 1,00,000 भविष्यति। भवत्या 1,00,000 भविष्यति, चिन्ता मास्तु। आपस में कलहः मास्तु। अहं दास्यामि धनं, चिन्ता मा कुर्वन्तु। अहं संस्कृतेन भाषे इत्यस्य मध्यमपुरुषवाक्यं भवति। अधुना अस्य उत्तरम् अद्य ये नागतवन्तः तेषां धनहानि तु अभवत्। सोचे होंगे कि अंतिम दिन है, क्या चले। तर्हि अस्य उत्तरं दास्यति इडामला। एक निमेष टाइमर आरंभं करोमि। तृतीयविकल्पं त्वं संस्कृतेन भाषसे। त्वं संस्कृतेन भाषसे। द्वितीयविकल्पं लॉक करोमि, अन्यथा समयः गच्छति। अस्तु, त्वं संस्कृतेन भाषसे इति समीचीनम् उत्तरम्। उत्तमं। भवती अपि अग्रिमे चक्रे गतवती। 1,00,000 भवत्याः सुरक्षितम् अस्ति। ततः ये अग्रिमे चरणे गतवन्तः तेषाम् अग्रे पश्यामः। द्वितीयं चक्रम् इतः आरम्भः भवति। यदि एतेषां प्रश्नानाम् उत्तरं सम्यक् दास्यन्ति तर्हि भवन्तः 2,00,000 प्राप्स्यन्ति। अत्र तावत् 1 निमेष तिष्ठन्तु। चलतु, कार्यं करोतु। अग्रिमः यः प्रश्नः अस्ति, भिन्नं गलं चिनुत। अस्य उत्तरं दास्यति धापू चौधरी। समयः आरम्भः भवति भवत्याः अधुना। कथमः विकल्पः?
चतुर्थः विकल्पः चतुर्थः विकल्पः भवती वदति सन्देहः अस्ति चेत् अन्यस्य सहायतां स्वीकर्तुं शक्नोति। समस्या नास्ति समस्या नास्ति तर्हि अग्रे चलामि। सङ्गणक महोदय विद्यसे भाषसे शङ्कसे। तर्हि सम्यक् एव उत्तरमस्ति भवत्याः। अत्र चिन्तयामि अहं किञ्चित् म्यूजिक् ऐड् कृत्वा स्थापयिष्यामि, येन सम्यक् उत्तरं भवति चेत् अग्रे किमपि तादृशं भवेत् न। अग्रिमे पुनः आगच्छति रिक्तस्थानाय उचितं विकल्पं चिनोतु। चत्वारः विकल्पाः सन्ति अत्र। रिक्तस्थानम् अनन्तरं चतस्रः सन्ति। अस्य उत्तरं दास्यति डॉक्टर सेजल मोदी महोदय। भवत्याः समयः अभवत्, आरम्भः इदानीं। तृतीयविकल्पः श्रुतयः चतस्रः सन्ति। ध्यानेन पश्यतु, अत्र तृतीयः विकल्पः अपि तथैव अस्ति, किञ्चित् समानमेव। चतुर्थः विकल्पः अपि अस्ति। भवत्याः पार्श्वे समयः अस्ति 10 सेकेण्ड् इत्यस्य। तृतीयविकल्पः तृतीयविकल्पे एव गच्छति। अस्तु सङ्गणक महोदय तृतीयविकल्पं चिनोतु। सम्यक् एव उत्तरमस्ति भवत्याः अपि। भवती अग्रिमे गणे अग्रिमे स्तरे गतवती। चलतु, शोभनम्। धन्यवादः। आनन्दः आगच्छति वा न प्रश्नपत्राणां तत्र करणे? हा, अग्रिमः प्रश्नः भवतां सम्मुखे अयमस्ति। अत्र उत्तरं दास्यति। अधुना क्रमानुसारम् अहं वदिष्यामि क्रमशः येषाम् अग्रे वदिष्यति। अस्य प्रश्नस्य उत्तरम् अनुष्ठा वर्मा। भवती यदि अस्य प्रश्नस्य उत्तरं न दास्यति तर्हि समूहात् पृथक् भविष्यति। हाँ, वदतु। द्विवचनान्त दुहितरौ लज्जेते इति वदति। भवती अन्यस्य कस्यापि सहायतां स्वीकर्तुं शक्नोति यदि इच्छति चेत्। कुङ्कुमाद्याजः भवत्याः सहायतार्थं वक्तुम् इच्छति। तृतीयविकल्पः दुहितारो लज्जेते। तृतीयः विकल्पः। तर्हि समीचीनं भवत्याः उत्तरमस्ति दुहितारौ लज्जेते। यदि अत्र भवती दुहिता लज्जते इत्यस्य बहुवचनान्तं वाक्यं भवति, किं भविष्यति? दुहितरः लज्जन्ते। दुहितरः लज्जन्ते। शोभनं, भवती तु इदानीं शिक्षिका अभवत्। एकस्मात् स्थानात् तु प्राप्तवती अस्ति सर्टिफिकेट् प्रमाणपत्रं न। चलति, शोभनम्। तर्हि मम कक्षामपि स्वीकरिष्यति वा न शिक्षिका महोदय? भवती तु शिक्षिका अभवत्। चलतु अग्रे चलामः। अग्रे यः प्रश्नः अस्ति अस्य उत्तरं कः दास्यति पश्यामि अहम्। अत्र अपर्णा शक्ति महोदय अस्ति। जानु इत्यस्य अन्तं लिङ्गं च चिनुत। भवत्याः समयः आरम्भः भवति अधुना। नपुंसकलिङ्ग। अत्र नपुंसकलिङ्गे तृतीयः विकल्पः चतुर्थः विकल्पः अस्ति। कथमं विकल्पं वदतु? उकारान्त नपुंसकलिङ्गः। ध्यानेन पश्यतु, अन्यथा पुनः भवती अपि 10,000 रूप्यकेषु आगमिष्यति। भवत्याः समयः समाप्तः। भवती समयेन उत्तरम् अनन्तरं इदानीं भवती पुनः आगतवती
तथैव शून्ये 10,000 रूप्यकाणि प्राप्स्यति। चिन्ता मा करोतु, भवती पुनः अग्रिमे आगच्छतु। न तर्हि अस्य सम्यक् उत्तरमस्ति उकारान्त नपुंसकलिङ्गम्। भवती आरम्भे तु सम्यक् उत्तरितवती, किन्तु अनन्तरं यदा वयं पृष्टवन्तः किञ्चित् सम्यक् उत्तरं न दत्तवती, अतः भवती पुनः 10,000 रूप्यकाणि एव प्राप्स्यति। चलतु, अग्रिमः प्रश्नः यः अस्माकं सम्मुखे भविष्यति तस्य उत्तरं दास्यति, वदामि एक निमेषः नाम। अग्रिमः यः प्रश्नः अस्ति सेजल मोदी महोदय वदिष्यति अस्य प्रश्नस्य उत्तरम्। तर्हि मरुत् महत् पुल्लिङ्ग् इत्यनयोः द्वितीयायाः द्विवचनान्तं रूपं चिनुत। भवत्याः समयः आरम्भः भवति अधुना। किं वदन्ति भवन्तः? चतुर्थ मरुतौ महान्तौ। मरुतौ महान्तौ। एकवारं ध्यानेन चिन्तनं कुर्वन्तु। सम्यक्, मरुतौ महान्तौ। इडामले किं वदति भवती? चतुर्थौ महोदय। प्रथमा विकल्पः न भविष्यति। न महोदय। तत्र महत् शब्दस्य महान् महान्तौ महान्तः एवं रूपं चलति, अतः अत्र महान्तौ इति समीचीनम्। आं महोदय। तकारान्त यथा भगवान् भगवन्तौ भगवन्तः न, तर्हि अत्र मरुतौ महान्तौ इति समीचीनः भविष्यति। चलतु, अग्रिमे अस्ति यः प्रश्नः तस्य उत्तरं दास्यति रमा महोदया बहुकालात् न उक्तवती। इदानीं पुनः द्वितीये चक्रे भवत्याः क्रमः आगच्छति। अधिकारी राजा इत्यनयोः पदयोः अन्तर्निर्देशं कुरुत। भवत्याः समयः आरम्भः भवति अधुना। अनन्तनिर्देशम् इत्युक्ते किमस्ति महोदय? अन्तर्निर्देशं कुरुते इत्युक्ते अन्त्यपदं किमस्ति, तस्य मूलप्रातिपदिकं किम्? अधिकारी अधिकारिन् नकारान्तम्। तर्हि भवती तत्र न आसीत् यत् किं भविष्यति, विकल्पद्वये गतवती, अतः अहं चिन्तयामि अधिकारिन् नकारान्तः शब्दः तु समीचीनः, किन्तु समयः समाप्तः, अतः भवती अहं चिन्तयामि अग्रिमे चरणे गन्तुं न शक्नोति। अग्रे अहं प्रयासं करिष्यामि यत् पुनः भवती अग्रे गच्छतु, अग्रिमे वारे पुनः आगच्छतु। अस्य उत्तरं तु अधिकारिणेव अस्ति, नकारान्तः, किन्तु भवती समयेन उत्तरं न दत्तवती। इतोपि इकारान्ते नकारान्ते च भवत्याः सन्देहः आसीत्, अतः अहं शोकसंवेदनां करोमि यत् भवती केवलं 10,000 रूप्यकाणि तः स्वीकृत्य गमिष्यति केवलम्। चलतु तर्हि अग्रे चलामः। अग्रिमः यः प्रश्नः अस्ति भवतां सम्मुखे अयमस्ति। अजन्तनपुंसकलिङ्गपदानि वर्तन्ते। अस्य प्रश्नस्य उत्तरं दास्यति ज्योत्स्ना दाते महोदये। भवत्याः समयः आरम्भः भवति अधुना।
दधि जानु फलम् एकवारं भवती ध्यानेन पश्यतु 10 सेकेण्ड् इतोपि अवशिष्टः अन्यथा असम्यक् भविष्यति चेत् भवती अपि 10,000 रूप्यकाणि प्राप्य इतः बहिः गमिष्यति। किं करोमि? द्वितीयः विकल्पः। अस्तु सङ्गणक महोदय कुञ्चिकां ददातु। दधि जानुफलं सम्यक् उत्तरमस्ति। तर्हि भवती अग्रिमे चरणे गच्छति। अग्रिमे वदिष्यति माधवी महोदय। कृपया भवती सज्जिता भवतु। मनसि इत्यस्य प्रथमा विभक्तेः द्विवचनं बहुवचनं च रूपं चिनुत। भवत्याः समयः अधुना आरम्भः भवति। न वदति भवती। प्रथमा विकल्पः। चलतु ज्योत्सना महोदय अपि बहिः अभवत्। इदानीं समयः समाप्तः। तर्हि इडामला भवती किं वदति? प्रथमा विकल्पः। मनसि मनांसि मनसि मनांसि प्रथमा विकल्पः। अस्तु अस्य प्रश्नस्य मनांसि प्रथमा विकल्पः। वाह शोभनम। तो ये चलिए नेट का प्रॉब्लम हो गया मुझे। मैं बोल रही थी आपको समझ नहीं रहा। अस्तु तर्हि ये 1,00,000 रूप्यकाणि प्राप्तवन्तः ते सर्वेपि 10,000 रूप्यकेषु पुनः पतितवन्तः। यतोहि अत्र उत्तरं समीचीनं नास्ति। अब 10,000 रुपये आ गई। हाँ अधुना तृतीय विकल्प। हाँ बस 10 मिनट और रुक जाइए, हम सबका जीरो करके चलेंगे। तृतीय विकल्प। तर्हि तृतीयः विकल्पः अत्र समीचीनः। मनसि मनांसि इति। चलतु तर्हि प्रायः सर्वेपि 10,000 रूप्यकेषु आगतवन्तः। अग्रिमः प्रश्नः यः अस्माकं सम्मुखे अस्ति तद्वदिष्यति रक्षिता महोदय। रिक्तस्थानाय यथोचितं विकल्पं चिनुत। वणिजः रिक्तस्थाने अत्र किं भविष्यति? भवत्याः समयः आरम्भः अभवत् अधुना। मृगः दलं ददति उत्पत्ति। एक बार भवती स्पष्टं करोतु। चतुर्थः विकल्पः भविष्यति अथवा प्रथमः विकल्पः अथवा द्वितीयः तृतीयः? चतुर्थः विकल्पः। अरे भवत्याः इदानीं क्रमः नासीत् इडामले। यदि नाम वदामि तदैव वदन्तु। तर्हि सम्यक् एव उत्तरमस्ति। पुनः हाँ रक्षिता महोदय पुनः 10,000 अग्रे गमिष्यति उपरि। चलतु। शिशूनां मधुरा अत्र का मधुरा इति वदिष्यति? कः? कुमकुमाद्या झा। भवत्याः समयः आरम्भः भवति इदानीं। कुमकुमाद्या झा। तृतीय विकल्पः वाक्। एक बार हम ध्यानेन पश्यतु। प्रथमः विकल्पः अपि तथैव भाति नास्ति? प्रथमा महोदय प्रथमा नास्ति।
प्रथममहोदय प्रथमः नास्ति रक्षिता महोदय भवती द्वितीयचरणे गतवती आसीत् न, पुनः आगच्छति। प्रथमे 10,000 एव आगच्छति भवती अपि। अत्र विकल्पायाः समीचीना अस्ति वाक्। वाक्, थर्ड ऑप्शन। चलतु, अग्रिमस्य प्रश्नस्य उत्तरं दास्यति। वच् शब्द धातु सम्यक् अस्ति वा न? वाक् तो वच् धातु सम्यक् महोदय न? वाक् इति यद् भवति शब्दः, तस्य रूपाणि चलन्ति। एक निमेष। वाक् वाचो वाचः, वाक् वाचो वाचः, चकारांत शब्द। आम्, तर्हि भवत्याः उत्तरम् असम्यक् अभवत्। तृतीये तत्र वाचा भवति। मनसा वाचा कर्मणा इति पठन्ति न। तर्हि अग्रिमे वदिष्यति स्वाति कीर्तने महोदय। अस्तु, अग्रिमः यः प्रश्नः आगच्छति तस्य उत्तरं दास्यति स्वाति कीर्तने महोदय। भवत्याः समयः आरम्भः भवति इदानीं। त्वं राजसे इत्यस्य लोट् लकारे विकल्पं चिनुत। त्वं राजे थे प्रथमः विकल्प। त्वं राजे थे। अस्तु, अत्र यः त्वं न 10 रूप्यकाणाम् अत्र व्यवस्था नास्ति। राजताम, दूसरा विकल्प। नहीं, तृतीय विकल्प, थर्ड ऑप्शन, थर्ड। वाह, इदानीं तु अनुष्ठा वर्मा अग्रे गच्छति। लोट लकार ना, दूसरा। त्वं राजस्व। इदानीम् अनुष्ठा वर्मा अनुष्ठायाः पश्यतु, सम्यक् उत्तरम् आसीत्। आं महोदय। बहु सम्यक्। तृतीय विकल्प महोदय, तृतीय अब सब बता लें तब बताओ लास्ट में एकदम। बहुत होशियार अस्ति भवती। मुझे पता है। चलतु, अग्रिमः प्रश्नः भवत्याः कृते एव भविष्यति। मुद धातोः लोट् लकारे मध्यम पुरुषे द्विवचनान्तं बहुवचनान्तं च रूपं चिनुत। इडामले भवत्याः एव अस्ति। मध्यम। आं महोदय, आं महोदय, आं महोदय। मोदध्वं तृतीय विकल्पम्। ध्यानेन पश्यतु, मुदेथे मुदद्वे तु न भविष्यति। न मोदे था मोदध्वम्। न भविष्यति। महोदय था मोद। बरोबर अस्ति महोदय। तृतीय विकल्प। आं महोदय। तर्हि भवती बहु हसति। बरोबर अस्ति। किं करोमि? तृतीयः विकल्पः अथवा बरोबर बरोबर आहे। बरोबर आहे। बरोबर आहे। शोभनम शोभनम। अब कोई कन्नड़ा में भी बोलेगा तो भी आपको समझ में आएगा बात। कन्नड़ा मध्ये किं वदन्ति? मुझे नहीं मालूम क्या बोलते हैं, मैं मराठी में बोलती अभी। अच्छा, न आता तु जानामि, मराठी उक्तवती। सम्यक्। चलतु तर्हि। तृतीय विकल्प।
हम्म, चीनी भाषा मन्दारिन् भाषां तु इदानीम् अहं पठन् अस्मि मध्ये मध्ये यदा समयः किञ्चित् किञ्चित् जानामि यथा जियै जियै नी हाओ तत्र वदति नी हाओ मा वा हेन् हाओ एवमेव तत्र इससे अच्छा तो आप कन्नड़ा पढ़ लेते। अब कन्नडा पाठयितुं महोदय, कोऽपि वक्ति भविष्यति चेत् तदा तु अस्मिन् पठिष्यामि न कोऽपि पाठयितुं तु चीनी भाषा से तो अच्छा इंडिया में इतनी भाषा है हमारे भारत देश। अब आप सिखाएंगी मराठी तो मैं मराठी सीख लूंगा बरोबर बरोबर अस्ति बरोबर आहे. हाँ बरोबर आहे ठीक बरोबर. अब हमारे अवधि में बोलते हैं अहे या आहा ना वाक्य के अनुसार का करत आहा क्या कर रहे हो का करत हुआ. हवा ये हो जाता है काय भोजपुरी करत में आहे. भोजपुरी में हवा हो जाता है हवा हुआ अवधि में हवा नहीं मचाते हैं अवधि रामचरितमानसस्य भाषा अस्ति त्वं सेवसे अनावश्यकरूपेण हसितुम् इच्छति चेत् म्यूट् कृत्वा हसतु अट्टहासं करोतु रावणवत् अग्रिमः अन्तिमः प्रश्नः अस्ति अस्माकं सम्मुखे त्वं सेवसे इत्यस्य लोट् लकारे परिवर्तनं कुरुत अद्यतनं मम डाटा 5G चलति तथापि 90% समाप्तम् अभवत् पश्यामि इदानीम् अस्य प्रश्नस्य उत्तरं यः न दत्तवान् सः एव दद्यात् तर्हि मीना मिस्त्री महोदय भवती वक्तुम् इच्छति अथवा ऐरल कुमार महोदय त्वं सेवस्व त्वं सेवस्व इति भवती वदति एकवारं भवती चिन्तयतु 10 सेकेण्ड् अवशिष्टः शीघ्रं वदतु किम् अवशिष्टः तदेव सम्यक् एकवचने तु हाँ तो अब त्वं सेवस्व मम कथनस्य अस्याः समयः अवशिष्टः आसीत् तर्हि यदि भवती वक्तुम् इच्छति स्म चेत् विशिष्टरूपाणि वा द्विवचनं भवतः तं सेवस्व सेव किम् अभवत् सेवस्व सेवेथां न भवितुमर्हति न महोदय अन्ये द्वे रूपाणि अहं न वक्तुं शक्नोमि इदानीं तु सेवस्व सेवेथां सेवध्वम् त्वं सेवस्व युवां सेवेथां यूयं सेवध्वम् अस्तु तर्हि अद्य 4 1 अद्य एतावदेव तर्हि अन्तिमरूपेण वयं समाप्तिं प्रति गच्छामः अत्र एकः जनः कच्चित् न भवति अत्र येषां सन्ति यावत् प्राप्तवन्तः इदानीम् अहं किञ्चित् कालानन्तरं प्रेषयिष्यामि समूहे स्वस्य धनं स्वीकुर्वन्तु न तर्हि शान्तिमन्त्रम् उक्त्वा विरमामः शान्तिमन्त्रं कः करिष्यति इडामला अस्तु आं महोदय. रक्षिता महोदय भवती रक्षिता महोदय इदानीम् उत्थापयति भवती तु करोति एव अद्य रक्षिता महोदय कुर्यात् आम्. सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित्
ओम शांति शांति शांति। अस्तु, धन्यवादः भवद्भ्यः सर्वेभ्यः। भवन्तः अद्य प्रश्नपत्रे उत्तमप्रकारेण एबीसी धन्यवादः। कः भविष्यति कोट्याधिपतिः इति कृतवन्तः। अहं भवद्भ्यः रूप्यकाणि प्रेषितवान् अस्मि। यस्य यावत् अभवत् ते तावत् स्वीकर्तुं शक्नुवन्ति। अस्तु न महोदय परीक्षा तु परश्वः भविष्यति न? परीक्षा परश्वः श्वः मन्ये अवकाशः स्यात्। कल सबके लिए छुट्टी हो सकती है। आम् महोदय। पूर्वतः रात्रौ भविष्यति। हाँ, श्वः परश्वः रात्रौ 8:00 अत्र तु रात्रौ 1:30 यत्र अहं वसामि मेल्बर्न् नगरे। तर्हि पश्यामि भवत्याः कृते यदि कापि व्यवस्था तु तथा संस्थाने न भवति। नास्ति न, अहम् उत्तिष्ठामि। उत्थाय परश्वः किञ्चित् पूर्वं शयनं करोतु भवती न, अनन्तरम् 1:00 स्थापयतु, अथवा किञ्चित् विलम्बेन यथा अहं ह्यः रात्रौ 11:00 निद्रा आगच्छति स्म। यदा तत्र शयनं कर्तुम् उद्यतः अभवं तदा शिक्षकस्य दूरवाणी आगता। अनन्तरं चिन्तितवान् कि